वागिरिष्ट्वालितो यज्ञे देवा मन्त्रान् जपन्ति नारायणं परं ब्रह्म विश्वस्यैकं सनातनम्। ॐ नमो नारायणाय। ॐ नमो नारायणाय। विश्वन्नारायणं देवम् अक्षरं परमं पदम् अनन्तं परमात्मानं सर्वभूतस्थितं प्रभुं। ब्रह्मा दक्षिणतो स्थितः वामे देवो महेश्वरः मध्यस्थो विष्णुरनन्तः विश्वबीजं सनातनं। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलम्। एको देवः सर्वभूतेषु गूढः सर्वव्यापी सनातनः तद्विष्णो परमं पदं सदा पश्यन्ति सूरयः। अनन्तोऽयं परब्रह्म विश्वात्मा विश्वरूपधृक् विष्णुर्ब्रह्मा शिवश्चैकम् एकं सत्यं सनातनम्। कर्मो हि ग्लानिमायाति लोकः शोकसमाकुलः तदा नारायणो देवः रामरूपेण अवतीर्यते। रघुकुलदीप भविष्यति धर्म संस्थापनाय हि। जय जय रघुनायक राम लोक शांति प्रदायक राम स्वाहा। अक्षरं परमं पदम् अनन्तं परमात्मानं सर्वभूतस्थितं प्रभुं। ब्रह्मा दक्षिणतो स्थितः वामे देवो महेश्वरः मध्यस्थो विष्णुरनन्तः विश्वबीजं सनातनम्। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलम्। एको देवः सर्वभूतेषु गूढ सर्वव्यापी सनातनः तद्विष्णो परमं पदं सदा पश्यन्ति सूरयः। अनन्तोऽयं परब्रह्म विश्वात्मा विश्वरूपधृक् विष्णुर्ब्रह्मा शिवश्चैकम् एकं सत्यं सनातनम्। धर्मो हि ग्लानिमायाति लोकः शोक
समाकुलः तदा नारायणो देवः रामरूपेण अवतीर्यते रघुकुलदीपः भविष्यति धर्म संस्थापनाय हि जय जय रघुनायक राम